हाँ। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। मित्राणि, सर्वेभ्यः नमः। पूर्वतने सत्रे वयं यं श्लोकं पठितवन्तः, तत्र एषः अर्थः आसीत्, भवान् दशार्णान् देशान् गच्छतु, भवतः गमनसमये दशार्णाः देशाः कीदृशाः भवन्ति इत्यस्य वर्णनं कृतमासीत्। कतिपयदिवसस्थायी हंसाः दशार्णाः सम्पत्स्यन्ते, दशार्णदेशाः एतादृशाः सम्भविष्यन्ति इति उक्तम् आसीत्। इदानीम् अग्रिमः श्लोकः। अग्रिमे श्लोके सः वदति, तेषां दिक्षु प्रथितविदिशा लक्षणां राजधानी गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्धा तीरोपान्तस्तनितसुभगं पास्यसि स्वादु यस्मात् सभ्रूभङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मि इति श्लोकः। तेषां दिक्षु प्रथितविदिशालक्षणां राजधानी गत्वा सद्यः फलम् अविकलं कामुकत्वस्य लब्धा तीरोपान्तस्तनितसुभगं पास्यसि स्वादु यस्मात् सभ्रूभङ्गं मुखम् इव पयः वेत्रवत्याः चलोर्मि इति पदविभागः। दशार्णदेशाः सन्ति। तेषां दशार्णदेशानां राजधानी अस्ति विदिशा नगरी। इदानीमपि मध्यप्रदेशे विदिशा नगरी अस्ति, अत्यन्तं प्रसिद्धा। सा विदिशा नगरी दशार्णदेशानां राजधानी अस्ति। प्रधाननगरी राज्ञां राजधानीति कथ्यते। राजधानी नाम या नगरी राज्ञां प्रधाना नगरी भवति, सा राजधानी इति कथ्यते। तो दशार्णदेशे एषा विदिशा नगरी राजधानी अस्ति। सा च दिक्षु प्रथिता अस्ति, सर्वासु दिक्षु ख्याता प्रसिद्धा अस्ति। तादृशी विदिशा लक्षणा राजधानी। लक्षणा शब्दस्य नाम इत्यर्थः। अतः विदिशा नाम्नी राजधानी अस्ति। तां विदिशा नाम्नीं राजधानीं गच्छतु। अत्र लक्षणा शब्दस्य नाम इत्यर्थः। पुनः इदं निवेदयितुम् इच्छामि। वयं सम्भाषणशिबिरपरम्परया ये प्रवृद्धाः, अस्माकं मनसि एकः अभिप्रायः भवति, एकस्य शब्दस्य एकः अर्थः, एकस्मिन् अर्थे एकः एव शब्दः प्रयोक्तव्यः इति अस्माकं मनसि काचित् धारणा भवति। काव्यलोके तद् विस्मर्तव्यम्। एकैकस्यापि शब्दस्य बहवः अर्थाः भवन्ति। बहुषु अर्थेषु एकः शब्दः प्रयुज्यते। तथा चिन्तनं कुर्मः चेत् अत्र
लक्षणा इति यः शब्दः अस्ति तस्य अत्र नाम इत्यर्थः। नाम इत्यर्थे लक्षणा शब्दः प्रयुक्तः अस्ति। अतः इदानीं तेषां तेषां नाम केषां दशार्णदेशानां तेषां दिक्षु प्रथित विदिता लक्षणा अनेकासु दिक्षु प्रसिद्धां विदिशा नाम्नीं राजधानीं गच्छतु। किमर्थं राजधानीं तां गच्छतु इति चेत् तत्र गच्छति चेत् तत्र गत्वा कामुकत्वस्य अविकलं फलं सद्यः एव लब्धा। कामुकत्वं विलासित्वं यदस्ति तस्य विलासित्वस्य अविकलं फलं संपूर्णं फलं। भवान् विलासी अस्ति, भवतः विलासित्वस्य संपूर्णं फलं तत्र गत्वा भवान् प्राप्तुं शक्नोति। तादृशं फलं लब्धा लप्स्यसे, त्वं लप्स्यसे अथवा त्वया लप्स्यते। अतः विदिशा नगरीं गच्छति चेत् भवान् तत्र कामुकत्वस्य संपूर्णं फलं लप्स्यते भवान्। किमर्थम् इति चेत् तत्र भवान् किं कर्तुं शक्नोति इति चेत् तत्र वेत्रवती नदी अस्ति। बाणभट्टस्य कादम्बरी इति ग्रन्थः अत्यन्तं प्रसिद्धः। कादम्बर्याः आरम्भे एव उक्तमस्ति शूद्रकः नाम महाराजः आसीत्। कुत्र आसीत् इति चेत् विदिशानगर्यां। सा च विदिशानगरी वेत्रवत्या परिगता अस्ति। वेत्रवती नद्याः तीरे विदिशा नाम नगरी अस्ति। सा शूद्रकस्य राजधानी आसीत् इति बाणभट्टस्य कादम्बर्यां भवतु नाम। इदानीं विदिशा नगरीं गच्छति चेत् तत्र एव वेत्रवती नदी अस्ति। भवान् वेत्रवती नद्याः तीरं गत्वा तीरोपान्ते स्तनितं करोति चेत्, गर्जितं करोति चेत्, तीरोपान्तस्तनितं करोति चेत् इतोपि सुभगं भवति, रमणीयं भवति। किमिति चेत् क्रियाविशेषणमस्ति एतत्। तीरोपान्तस्तनितसुभगं वेत्रवत्याः पयः पास्यसि। तस्याः वेत्रवत्याः नद्याः पयः जलं यदस्ति तदत्यन्तं स्वादु अस्ति। तद् वेत्रवत्याः स्वादु पयः भवान् पास्यति। कथम् इति चेत् क्रियाविशेषणं तीरोपान्तस्तनितसुभगं। तीरोपान्ते स्तनितं करोति चेत् तेन इतोपि रमणीयं भवति। तथा तद् वेत्रवत्याः पयः भवान् पास्यसि, निश्चयेन भवान् पास्यति, त्वं पास्यसि। कथमिव इति चेत् अत्र एका उपमा दर्शिता अस्ति। सभ्रूभङ्गं मुखमिव वेत्रवत्याः चलोर्मिपयः। वेत्रवत्याः शरीरे नाम नद्याः प्रवाहे ऊर्मयः भवन्ति। ऊर्मयः नाम तरङ्गाः। चलोर्मि यत्र ऊर्मयः चलन्तः भवन्ति। ऊर्मि शब्दः पुल्लिङ्गोऽपि अस्ति स्त्रीलिङ्गोऽपि अस्ति। यत्र ऊर्मयः चलन्तः भवन्ति, चलत्तरङ्गा वेत्रवती नदी अस्ति। चलोर्मिपयः, यस्याः नद्याः जलं चलोर्मि अस्ति।
तरंगाः चलन्तः भवन्ति तादृशं पयः पास्यसि। कथं पास्यति इति चेत् सभ्रूभङ्गं मुखमिव। तत्र अन्योपि विषयः उक्तः अस्ति। मेघः कश्चन नायकः, नदी तस्य नायिका अस्ति। नायिकायाः मुखस्य पानं यथा करोति तथा सा भ्रूभङ्गं कुर्वती भवति। सभ्रूभङ्गं मुखमिव, भ्रूभङ्गसहितं मुखम् इव वेत्रवत्याः चलोर्मि पयः भवान् पातुं शक्नोति। इदं किमर्थम् उक्तम् अस्ति इति चेत् श्लोकस्य पूर्वार्धे उक्तम् अस्ति कामुकत्वस्य सम्पूर्णं फलं भवान् लप्स्यते इति उक्तम् अस्ति। तदर्थमेव उत्तरार्धे एषा उपमा दर्शिता अस्ति। तर्हि अन्वयम् इदानीं चिन्तयामः। तेषां नाम तेषां दशार्ण देशानां दिक्षु नाम सर्वासु दिक्षु प्रथित विदिशा लक्षणां राजधानी प्रसिद्धा या विदिशा नाम्नी राजधानी अस्ति तां विदिशा लक्षणां राजधानी गत्वा सद्यः शीघ्रमेव कामुकत्वस्य अविफलम् अविकलं फलं विलासित्वस्य संपूर्णं फलं भवान् लब्धा लब्ध्वा इत्यपि पाठान्तरमस्ति। भवान् लब्धा भवान् लप्स्यते अथवा भवता लप्स्यते उभयतापि अस्ति। अनन्तरं किमर्थम् इति चेत् यस्मात् कारणात् तत्र गत्वा भवान् तीरोपान्तस्तनित सुभगं स्वादु वेत्रवत्याः चलोर्मि पयः सभ्रूभङ्गं मुखमिव पास्यसि। वेत्रवत्याः मधुरं जलमस्ति, तत् जलं नायकः नायिकायाः मुखमिव भवान् पातुं शक्नोति। अतः एव भवतः विलासित्वस्य अविकलं फलं सिद्ध्यति इति अस्मिन् श्लोके वर्णनं कृतमस्ति। अग्रे अस्ति एकः श्लोकः अत्र परित्यक्तः अस्ति, चिन्ता करणीया नास्ति। मध्ये पुनः एकः नीचैराख्यः गिरिः लभ्यते। एकः पर्वतः अस्ति, तस्मिन् पर्वते भवान् नीचैः इत्याख्ये पर्वते आवश्यकं चेत् विश्रामनिमित्तं किञ्चित् कालं स्थित्वा ततः अग्रे गच्छतु इति वदन् अस्ति। तत् अस्मिन् श्लोके अस्ति। विश्रान्तः सन् व्रजवन नदी तीरजानां निषिञ्चन् उद्यानानां नवजलकणैः यूथिका जालकानि गण्डस्वेदापनयन रुजा क्लान्तकर्णोत्पलानां छायादानात् क्षणपरिचितः पुष्पलावीमुखानाम्। विश्रान्तः सन् व्रज वननदी तीरजानां निषिञ्चन् उद्यानानां नवजलकणैः यूथिका जालकानि गण्डस्वेदापनयन रुजा क्लान्तकर्णोत्पलानाम् एकः एव शब्दः। छायादानात् क्षणपरिचयः पुष्पलावी मुखानाम्। पदविभागः एकत्रैव करणीयः अस्ति। नीचैराख्यः गिरिः अस्ति इति पूर्वतने श्लोके अस्ति। अस्माभिः सः श्लोकः न स्वीकृतः।
तस्मिन् पर्वते विश्रान्तः सन् कञ्चित् कालं विश्रान्तिं स्वीकृत्य ततः अग्रे व्रज विश्रान्तः सन् ततः अग्रे व्रज। किं कुर्वता गन्तव्यं भवता इति चेत् किञ्चिदिव जलसेचनं कुर्वता गन्तव्यम्। तदेव वदति वन नदी तीरजानाम् उद्यानानां वननद्यः सन्ति। वेत्रवती इति एका नदी इदानीम् उक्ता अस्ति, अन्याः अपि काश्चन लघ्व्यः नद्यः स्युः एव। वननद्यः सन्ति। वननदीनां तीरे उद्यानानि सन्ति। तानि उद्यानानि मनुष्यैः निर्मितानि न सन्ति। अत एव शब्दप्रयोगः कृतः अस्ति वननदी तीरजानाम् उद्यानानां। वननदी तीरे यानि स्वयं जातानि सन्ति तादृश उद्यानानि सन्ति। तादृश उद्यानानां यूथिका जालकानि, तत्र यूथिका जालकानि भवन्ति। यूथिका जालकानि इति शब्दस्य अर्थः अस्ति मागधी कुसुम मुकुलानि। मागधी पुष्पम् इति मल्लिका पुष्पेषु एव कश्चन प्रभेदः इत्यपि वदन्ति। अतः तादृश मल्लिका पुष्पाणि तत्र भवन्ति। तेषु मागधी पुष्पाणां मुकुलानि भवन्ति। पूर्णतः विकसितानि पुष्पाणि न, तानि च मुकुलितानि मुकुलानि सन्ति। तादृशानि यूथिका जालकानि सन्ति। तानि नवजलकणैः निषिञ्चन् गच्छतु। भवता नीतानि नूतनानि जलानि सन्ति। सकृत् वमनं कृत्वा पुनः नूतनं जलं संगृहीतवान् अस्ति, तन्नवजलम् अस्ति। तन्नवजलकणैः तानि यूथिका जालकानि यानि सन्ति, मल्लिका पुष्पाणां कुड्मलानि यानि सन्ति, तानि निषिञ्चन् अग्रे गच्छतु। पुनः वदति गण्डस्वेदापनयनरुजा क्लान्तकर्णोत्पलानां छायादानात् क्षणपरिचितः पुष्पलावीमुखानां। तत्र काश्चन युवतयः किं कुर्वत्यः भवन्ति इति चेत् पुष्पाणां चयनं कुर्वत्यः भवन्ति। पुष्पलाव्यः भवन्ति। पुष्पाणि याः लान्ति, पुष्पाणि अवचित्य नयन्ति, ताः पुष्पलाव्यः पुष्पावचायिकाः भवन्ति। ताः पुष्पलाव्यः कर्णयोः उत्पलं धृतवत्यः भवन्ति। उत्पलं पुष्पविशेषः। उत्पलं कर्णाभरणरूपेण धृतवत्यः भवन्ति। ताः इदानीं पुष्पाणाम् अवचयनं कुर्वत्यः भवन्ति। पुष्पाणां नाम साक्षात् पुष्पाणां न, पुष्पमुकुलानां कुड्मलानां चयनं कुर्वत्यः भवन्ति। मम मित्रं शतावधानी गणेशः एतस्य व्याख्यानम् एवम् उक्तवान् अस्ति। अपराह्णकाले, मध्याह्नकाले न, अपराह्णकाले एताः पुष्पाणाम् अवचयनं कुर्वन्ति। कुड्मलानां, तेषां कुड्मलानाम् अवचयनं कृत्वा अनन्तरं बन्धनं कृत्वा रात्रौ चन्द्रिकायां स्थापयन्ति। प्रातः पुष्परूपेण विकसितानि भवन्ति। अतः ताः पुष्पलाव्यः कुड्मलानामेव संग्रहणं कुर्वन्ति अपराह्णकाले। अतः एव
यदा एवं कुर्वत्यः भवन्ति तासां गण्डस्थले स्वेदः भवति। आतपः पतति इति कारणतः गण्डस्थले स्वेदः भवति। गण्डस्थले यः स्वेदः उत्पन्नः अस्ति स्वेदस्य अपनयनार्थं पुनः पुनः प्रयत्नं कुर्वन्ति, एवं एवं कुर्वन्ति। अतः गण्डस्वेदापनयन कारणतः तत्र रुजा भवति। रुजा नाम पीडा भवति। एतया पीडया कर्णोत्पलानि यानि सन्ति तानि कर्णोत्पलानि क्लान्तानि भवन्ति, म्लानानि भवन्ति। प्रत्यग्रं कर्णोत्पलं धृतमासीत्, उत्पलं धृतमासीत्, तदिदानीं पुनः पुनः हस्तस्पर्शः क्रियते, गण्डस्वेद अपनयनार्थं प्रयत्नः क्रियते इति कारणतः तानि म्लानानि भवन्ति। तादृशीनां पुष्पलावीमुखानां पुष्प नयनं याव कुर्वन्ति, पुष्पावचयनं याः कुर्वन्ति तासां युवतीनां मुखानां छायादानं भवान् करोतु। यदा ताः एवं श्रान्ताः भवन्ति तदा भवान् उपरि गत्वा छायां ददाति चेत् छायादानात् तासां मुखानां क्षणपरिचितः भवति। क्षणं यावत् भवान् अत्यन्तं परिचितः भवति। महति आतपे यदा चलन्तः भवामः तदा अकस्मात् सूर्यस्य अस्माकं च मध्ये मेघः आगच्छति चेत् क्षणं यावत् छाया प्राप्यते अस्माभिः। तथा छाया प्राप्ता चेत् वयं पश्यामः कथम् एषा छाया प्राप्ता इति अत्यन्तं कृतज्ञतया पश्यामः। एवमेव भवान् यदि तासां मुखानां छाया दानं करोति तर्हि भवान् तासां क्षणपरिचितः भवति। क्षणं यावत् अत्यन्तं प्रीतिपात्रं परिचितः भवति। एतादृशः भूत्वा भवान् अग्रे गच्छतु। पुनः वदामि, नीचैराख्ये गिरौ कञ्चित् कालं विश्रान्तः सन् अनन्तरं भवान् वननदीतीरजानां वननद्याः तीरे जातानाम् उद्यानानां यूथिका जालकानि मल्लिका सदृश पुष्पाणां कुड्मलानि यानि सन्ति तानि नवजलकणैः निषिञ्चन्, नूतनैः जलकणैः तेषां सेचनं कुर्वन् भवान् अनन्तरं गण्डस्वेदापनयन रुजा क्लान्तकर्णोत्पलानां याः गण्डस्थले उत्पन्नस्य स्वेदस्य अपनयनेन पीडाम् अनुभवन्त्यः भवन्ति, तया पीडया यासां कर्णोत्पलानि क्लान्तानि भवन्ति तासां पुष्पलावीमुखानाम्, एतादृशमुखं पुष्पलावीमुखम् इत्यस्यैव तद्विशेषणम्। अतः पुष्पलावीमुखानां पुष्पावचायिकानां मुखानां छायादानात्, छायायाः कल्पनात् क्षणपरिचितः भूत्वा, क्षणं यावत् परिचितः भूत्वा अग्रे व्रज इति एतस्य श्लोकस्य अर्थः। ततः अग्रिमः श्लोकः अस्ति, वक्रः पन्थाः यदपि भवतः प्रस्थितस्योत्तराशाम् सौधोत्संग प्रणय विमुखो मास्मभूरुज्जयिन्याः विद्युद्दामस्फुरितचकितैः तत्र पौराङ्गनानां लोलापाङ्गैर्यदि न रमसे लोचनैर्वञ्चितोऽसि। अत्यन्तं प्रसिद्धं पद्यम् इदमस्ति। वक्रः
पंथाः यदपि भवतः प्रस्थितस्य उत्तराशाम् सौधोत्संग प्रणय विमुखः मा स्म भूः उज्जयिन्याः विद्युद्दाम स्फुरित चकितैः तत्र पौरांगनानां लोलापांगैः यदि न रमसे लोचनैः वंचितोऽसि। वयं जानीमः कालिदासस्य जन्मस्थानं किमिति अधुनापि यद्यपि न निर्णीतम् इति वदन्ति, किन्तु प्रायः सः उज्जयिन्यभिजनः, उज्जयिन्यां जातः, उज्जयिनी एव तस्य जन्मस्थानम् इति साधारणतया सर्वैः विश्वस्यते। अतः तस्याः उज्जयिन्याः विषये तस्य महती श्रद्धा, महती प्रीति। सः इदानीं यक्षस्य मुखात् मेघमुद्दिश्य सः वदन्नस्ति, रामगिरितः भवान् अग्रे अग्रे गत्वा दशार्णदेशान् गत्वा ततः साक्षात् हिमाचल प्रति गच्छति चेत्, ऋजुमार्गेण गच्छति चेत् साक्षात् गन्तुं शक्यते। मध्ये भवता उज्जयिनी नगरं प्रत्यपि गन्तव्यम्। उज्जयिनी गन्तव्या चेत् भवतः ऋजुः मार्गः न भवति, भवतः मार्गः किञ्चिदिव कुटिलः भवति, वक्रः भवति। भारतस्य मानचित्रं गृहीत्वा पश्यामश्चेत् नागपुरतः अग्रे साक्षात् स्ट्रैट् लाइन लिखामः चेत् हिमालयं प्रति गन्तुं शक्यते। मध्ये उज्जयिनी अस्ति, किञ्चित् पश्चिमतः भवति। अतः उज्जयिनीं प्रति गत्वा गमनम् इत्युक्ते मार्गः किञ्चिदिव वक्रः भवति। अतः यदपि भवतः वक्रः पन्थाः, यदपि शब्दस्य अर्थः यद्यपि, उत्तराशां प्रति प्रस्थितस्य भवतः, भवान् कुत्र प्रस्थितः इति चेत् उत्तराशाम्, उत्तरदिशं प्रति प्रस्थितः, हिमालयं प्रति प्रस्थितः। उत्तराशां प्रति प्रस्थितस्य भवतः यद्यपि वक्रः पन्थाः भवति, तर्हि अपि भवान् उज्जयिन्याः दर्शनात् विमुखः मा भवतु। उज्जयिनीं प्रति न गच्छामि इति मा चिन्तयतु। उज्जयिन्याः प्रणयात्, उज्जयिन्याः प्रेम्णः भवान् विमुखः मा भवतु। कीदृश्याः उज्जयिन्याः इति चेत् सौधोत्संग प्रणय विमुखः मा स्म भूरुज्जयिन्याः। उज्जयिन्या महामहासौधानि सन्ति। सौधानाम् उत्सुंगेषु, उत्संगेषु क्षन्तव्यम्, उत्सुंग इति आगच्छति मम मुखात्। सौधोत्संग, उत्संग शब्दस्य उपरि भागः इत्येव अर्थः लिखितः अस्ति। सौधानाम् उत्संग विषये भवतः प्रणयः, प्रेम भवतु, तस्मात् विमुखः मा भवतु भवान्। सौधोत्संग प्रणय विमुखः मा स्म अभूः, मा भूत् इति प्रथमपुरुषे उच्यते, मा अभूः मध्यमपुरुषे प्रयोगः कृतः अस्ति। त्वम् उज्जयिन्याः सौधोत्संग प्रणय विमुखः मा भूः, मा स्म भूः, मा भवतु। किमर्थम् इति चेत् अग्रिम भागे वदति सः, विद्युद्दाम स्फुरित चकितैः तत्र पौरांगनानां लोलापांगैः यदि न रमसे लोचनैः वंचितोऽसि। तेषु सौधेषु, सौधानाम् उत्संगेषु पौरांगनाः स्थितवत्यः भवन्ति। उज्जयिनी नगरस्य नार्यः तत्र स्थितवत्यः भवन्ति। तासां
लोचनानि कीदृशानि इति चेत् विद्युद्दामस्फुरितचकितानि विद्युद्दाम विद्युतः प्रकाशः यः अस्ति तेन कदाचित् मेघमध्ये विद्युतः स्फुरणं भवति चेत् अनुक्षणं तानि लोचनानि चकितानि भवन्ति। चकितानि नाम भीतानि इति तात्पर्यम्। चकितहरिणी इति शब्दस्य प्रयोगः कालिदासेन अग्रे कृतः अस्ति। मृगाक्षी तो मृगनयनं मृगस्य नेत्रं हरिणस्य नेत्रम् अत्यन्तं सुन्दरम् इति प्रसिद्धम्। अत एव हरिणाक्षी मृगाक्षी इत्यादीनि नामानि सन्ति। तत्रापि भीतायाः हरिण्याः लोचनम् इतोपि सुन्दरं। चकितहरिणी प्रेक्षणा इति अग्रे प्रयोगः कृतः अस्ति। अतः इदानीं विद्युद्दामकारणतः तासां लोचनानि चकितानि भवन्ति। तादृशानि विद्युद्दामस्फुरितचकितानि पौराङ्गनानां लोचनानि। पुनः तानि च लोचनानि कीदृशानि इति चेत् लोलापाङ्गानि। यत्र अपाङ्गानि अपाङ्गानि नाम कर्णस्य अन्तिमः भागः तानि अत्यन्तं लोलानि भवन्ति। इतस्ततः सञ्चलनं भवति। यदा भीतिः भवति इतस्ततः पश्यामः तथा लोलापाङ्गानि भवन्ति लोचनानि। तादृशानि लोलापाङ्गानि लोचनानि पश्यन् भवान् रमणं करोतु। तासां लोचनानि दृष्ट्वा भवान् सन्तोषम् अनुभवतु। तादृशैः लोचनैः भवान् यदि न रमते तर्हि निश्चयेन भवान् वञ्चितः अस्ति। यदि एतस्य दर्शनं न करोति, यदा विद्युतः स्फुरणं भवति तदा उज्जयिनी नगरस्य याः वनिताः सन्ति तासां स्फुरितचकितानि विद्युद्दाम स्फुरितचकितानि लोलापाङ्गानि लोचनानि अत्यन्तं प्रेक्षणीयानि भवन्ति। तादृशैः लोचनैः भवान् यदि न रमते तर्हि निश्चयेन भवान् वञ्चितः। जन्म प्राप्य अपि भवान् तैः नेत्रैः यदि न क्रीडति तर्हि भवतः जन्म व्यर्थम्। वञ्चितः भवान्। केषाञ्चित् मुखानाम् अहं एवमपि व्याख्यानं श्रुतवान्, लोचनैः वञ्चितोऽसि। लोचनानि सन्ति चेदपि भवान् वञ्चितः न, तथा अर्थः नास्ति। लोचनैः वञ्चितः इत्यर्थः न। लोचनैः इत्यस्य अन्वयः यदि लोचनैः भवान् न रमते तर्हि वञ्चितः अस्ति। जन्म अस्ति चेदपि भवान् वञ्चितः भवति। तर्हि पुनः आरम्भतः वदामि। उत्तराशां प्रस्थितस्य भवतः यदपि नाम यद्यपि वक्रः पन्थाः भवति तर्हि अपि सौदोत्सङ्गप्रणय विमुखः उज्जयिन्याः सौदोत्सङ्गप्रणय विमुखः मास्म भूः। अनन्तरं विद्युद्दामस्फुरितचकितैः तत्र विद्युद्दामस्फुरितचकितैः पौराङ्गनानां लोलापाङ्गैः लोचनैः यदि न रमसे तर्हि निश्चयेन त्वं वञ्चितः असि, वञ्चितोऽसि। उज्जयिन्याः दर्शनं सर्वथा करणीयमेव इति स्पष्टम् अभिप्रायम् अत्र उक्तवान् अस्ति कालिदासः। अत्रैव समापनं कुर्मः।